ओम श्री महागणेशाय नमः। श्री गुरुभ्यो नमः। महाकवि श्री मयूर प्रणीतं सूर्यशतकं जंभारातीभकुंभोद्भवमिव ददतः सांद्रसिंदूररेणुं रक्तासिक्ता इवौघैः उदयगिरितटी धातुधारा द्रवस्य आयान्त्यातुल्यकालं कमलवनरुचे वारुणावो विभूत्यै भूयासुर्भासयन्तो भुवनमभिनवा भानवो भानवीयाः भक्तिप्रह्वाय दातुं मुकुलपुटकुटीकोटरक्रोडलीनां लक्ष्मीमाक्रष्टुकामा इव कमलवनोद्घाटनं कुर्वते ये कालाकारांधकारानन पतित जगत् साध्व सध्वंस कल्याः कल्याणं वः क्रियासुः किसलय रुचयस्ते कराः भास्करस्य गर्भे श्वंभोरुहाणां शिखरिषु च शिताग्रेषु तुल्यं पतन्तः प्रारंभे वासरस्य युपरति समये चैकरूपास्तथैव निष्पर्यायं प्रवृत्तास्त्रिभुवन भवन प्रांगणे पान्तु युष्मान् ऊष्माणं संतताध्वश्रमजमिव भृशं बिभ्रतो ब्रध्नपादाः प्रभ्रश्यत्युत्तरीयत्विषितमसितमुद्वीक्ष्य वीतावृतीन् प्राक् जन्तूंस्तन्तून्यथायानतनु वितनुते तिग्मरोचिर्मरीचीन् ते सान्द्रीभूय सद्यः क्रमविशदशाशादशाली विशालं शश्वत्सम्पादयन्तोऽम्बरममलमलं मङ्गलं वो दिशन्तु न्यक्कुर्वन्नौषधीशे मुषितरुचिशुचे वौषधीः प्रोषिताभाः भास्वद्ग्रावोद्गतेन प्रथममिव कृताभ्युद्गतिः पावकेन पक्षच्छेदव्रणासृत इव दृषदो दर्शयन् प्रातरद्रे आताम्रस्तीव्रभानोरनभिमतनुदे स्ताद्गभस्त्युद्गमो वः शीर्णघ्राणाङ्घ्रिपाणीन् व्रणिभिरपघनैः घर्घराव्यक्तघोषान् दीर्घाघ्रातानघौघैः पुनरपि घटयत्येक उल्लाघयन्यः घर्मांशोस्तस्य वोऽन्तर्द्विगुणघनघृणानिघ्ननिर्विघ्नवृत्तेः दत्तार्घाः सिद्धसङ्घैः विदधतु घृणयः शीघ्रमम्भो विधातम् बिभ्राणावामनत्वं प्रथममथ तथैवांशवः प्रांशवो वः क्रान्ताकाशान्तरालास्तदनु दश दिशः पूरयन्तस्ततोऽपि ध्वान्तादाच्छिद्यदेवद्विष इव बलितो विश्वमाश्वश्नुवानाः कृच्चाण्युच्छ्राय हेलोपहसितहरयो हारिदश्वा हरन्तु उद्गाढेनारुणिन्ना विदधति बहुलं योरुणस्यारुणत्वं मूर्धोऽधूतौघलीनक्षतरुधिररुचो ये रथाश्वाननेषु शैलानां शेखरत्वं श्रितशिखरिशिखास्तन्वते ये दिशन्तु प्रेङ्गन्तः खेखरांशोः खचितदिनमुखास्ते मयूखाः सुखं वः दत्तानन्दाः प्रजानां समुचितसमयाकृष्टसृष्टैः पयोभिः पूर्वाह्ने विप्रकीर्णा दिशि दिशि विरमत्यह्निसंहारभाजः दीप्तांशोर्दीर्घदुःखप्रभवभवभयोदन्वदुत्तारणावो गावो वः पावनानां परमपरिमितां प्रीतिमुत्पादयन्तु बन्धध्वंसैकहेतुम् शिरसि नतिरसाबद्ध सन्ध्याञ्जलीनां लोकानां ये प्रबोधं विदधति विपुलां भोजखण्डाशयेव युष्माकं ते स्वचित्तप्रथित पृथुतरप्रार्थनाकल्पवृक्षाः कल्पन्तां निर्विकल्पं दिनकरकिरणाः केतवः कल्मषस्य धारारायोधनायापदि सपदि करालम्बभूताः प्रपाते तत्त्वालोकैकदीपास्त्रिदश पतिपुरप्रस्थितौ वीथ्य एव निर्वाणोद्योगि योगि प्रगमनिजतनुद्वारि वेत्रायमाणाः
त्रायन्तां तीव्रभानोः दिवस मुखसुखा रश्मयः कल्मषाद्वः प्राचिः प्रागाचरन्त्यो नतिचिरमचले चारुचूडामणित्वं मुञ्चन्त्यो रोचनाम्बः प्रचुरमिव दिशा मुच्छकैश्चर्चनाय चाटुत्कैश्चक्रनाम्नां चतुरमविचलैः लोचनैरर्च्यमानाः चेष्टन्तां चिन्तितानामुचितम् अचरमाश्चण्डरुचिरुचोवः एकं ज्योतिर्दृशौ द्वे त्रिजगति गदितान्यब्जजास्यैश्चतुर्भिः भूतानां पञ्चमं यान्यलमृतुषु तथा षट्सु नानाविधानि युष्माकं तानि सप्त त्रिदश मुनिनुतान्यष्ट दिग्भाञ्जिभानोः यान्तिः प्राह्णेनवत्वं दश दधतु शिवं दीधितीनां शतानि आवृत्तिभ्रान्तविश्वाः श्रममिव दधतः शोषिणः स्वोष्मणेव ग्रीष्मे दावाग्नितप्ता इव रसमसकृत्ये धरित्र्याधयन्ति ते प्रावृष्यात्तपानातिशयरुज इवोद्वान्तयितो याहि मर्तौ मार्तण्डस्या प्रचण्डाश्चिरमशुभभिदे भीषवो वो भवन्तु तन्वानादिग्वधूना समधिकमधुरालोकरम्यामवस्थाम् आरूढप्रौढिलेशोत्कलितकपिलिमालङ्कृतिः केवलैव उज्जृम्भाम्भोजनेत्रद्युतिनिदिनमुखे किञ्चिदुद्भिद्यमाना श्मश्रुश्रेणीव भासाम् दिशतु दशशती शर्मघर्मत्विशोभः मौलिन्दोर्मैषमोषिद्युतिमिति वृषभाङ्केन यः शङ्किनेव प्रत्यग्रोद्घाटिताम्भोरुह कुहरगुहासुस्थितेनेव धात्रा कृष्णेन ध्वान्तकृष्णस्वतनुपरिभवत्र स्नुनेव स्तुतोलम् त्राणाय स्ताप्तनीयानपि तिमिररिपोः सत्विषामुद्गवो वः विस्तीर्णं व्योमदीर्घा सपदि दश दिशो व्यस्तवेलाम्भसोऽब्धीन् कुर्वद्भिर्दृश्यनानानगरनगा भोगपृथ्वीं च पृथ्वीं पद्मिन्युच्छ्वास्यते यैरुषसि जगदपि ध्वंसयित्वा तमिस्राम् उस्रा विस्रंसयन्तु द्रुतमनभिमतं ते सहस्रत्विशोभः अस्तव्यस्तत्त्वशून्यो निजरुचिरनिशानश्वरः कर्तुमीशो विश्वं वेश्मेव दीपः प्रतिहततिमिरं यः प्रदेशस्थितोऽपि दिक्कालापेक्षयासौ त्रिभुवनमटतस्तिग्मभानोर्नवाख्यां यातः शातक्रतव्यां दिशि दिशतु शिवं सोर्चिषामुद्गमो वः मागान्म्लानीं मृणाली मृदुरिति दययेवाप्रविष्टो हि लोकं लोकालोकस्य पार्श्वम् प्रतपति न परं यस्तदाख्यार्थमेव ऊर्ध्वं ब्रह्माण्डखण्डस्फुटन भयपरित्यक्तदैर्घ्यो द्युसीम्नि स्वेच्छावश्यावकाशावधिरवतु स वः तापनो रोचिरोघः अश्यामः काल एको न भवति भुवनान्तोऽपि वीतेऽन्धकारे सद्यः प्रालेयपादो न विलयमचलमचलश्चन्द्रमा अप्युपैति बन्धः सिद्धाञ्जलीनां न हि कुमुदवनस्यापि यत्रोज्जिहाने तत्प्रातः प्रेक्षणीयं दिशतु दिनपतेर्धाम कामाधिकं वः यत्कान्तिं पङ्कजानां न हरति कुरुते प्रत्युताधिक्यरम्यां नोधत्ते तारकाभां तिरयति नितरामाशु यन्नित्यमेव कर्तुं नालं निमेषं दिवसमपि परं यत्तदेकं त्रिलोक्याः चक्षुः सामान्यचक्षुर्विसदृशमघवित् भास्वतस्तान्महो वः क्ष्मांक्षेपीयः क्षपाम्बः शिशिरतरजलस्पर्शतर्षाद् तदेव त्रितेव द्रागाशा नेतुमाशाद्विरदकरसरः पुष्कराणीव बोधम् प्रातः प्रोल्लङ्घ्य विष्णोः पदमपि घृणयेवातिवेगाद्दवीयसि उद्धामद्योतमानादहतु दिनपतेर्दुर्निमित्तं द्युतिर्वः नो कल्पापाय वायोरदय रयदळक्ष्माधरस्यापि गम्या
गाढ़ोद्गीर्णोज्ज्वल श्रीरह निरहिता नोतमः कज्जलेन प्राप्तोत्पत्तिः पतंगान्न पुनरुपगता मोषमुष्णत्विशो वह्वो वर्तिः सैवान्यरूपा सुखयतु निखिलद्वीपदीपस्य दीप्तिः निःशेषाशावपूरप्रवण गुरुगुणश्लाघनीयस्वरूपा पर्याप्तं नोदयादौ दिनगमसमयोपप्लवेऽप्युन्नतैव अत्यन्तं यानभिज्ञाक्षणमपि तमसा साकमेकत्र वस्तुं ब्रध्नस्येद्धारुचिर्वो रुचिर्व रुचितस्याप्तये वस्तुनोऽस्तु बिभ्राणशक्तिमाशु प्रशमित बलवत्तारकौर्जित्य गुर्वी कुर्वाणो लीलयाघः शिखिनमपि लसच्चन्द्रकान्तावभासम् आदध्यादन्धकारे रतिमतिशयिनीमावहन् वीक्षणानां बालो लक्ष्मीमपारामपर इव गुहो अहर्पते रातपोवः ज्योत्स्नाशाकर्षपाण्डुद्युतितिमिरमशीशेषकल्माषमीषजृम्भोद्भूतेन पिङ्गं सरसिजरजसा सन्ध्यया षोडशोचिः प्रातः प्रारम्भकाले सकलमपि जगच्चित्रमुन्मीलयन्ती कान्तिस्तीक्ष्णत्विशोक्ष्णाम् मुदमुपनयतात्तूलिके वातुलाम्बः आयान्ति किं सुमेरोः सरणिररुणिता पद्मरागैः परागैः आहोस्वित्स्वस्य महारजन विरचिता वैजयन्ती रथस्य माञ्जिष्ठी पृष्ठवाहावलि विधुतशिरश्चामरालीनुलोकैः आशङ्क्यालोकितैव लोकितैवं सवितुरघनुदे स्तात्प्रभात प्रभावः ध्वान्तध्वं संविधत्तेन तपति रुचिमन्नातिरूपं व्यनक्ति न्यक्त्वं नीत्वापि नक्तं न वितरतितरां तावदह्नस्त्विषं यः सप्रातर्मा विरंसीद सकलपटिमा पूरयन्युष्मदाशाम् आशाकाशावकाशावतरण तरुणप्रक्रमो अर्कप्रकाशः तीव्रं निर्वाणहेतुर्यदपि च विपुलं यत्प्रकर्षेण चाणु प्रत्यक्षं यत्परोक्षं यदिह यदपरं नश्वरं शाश्वतं च यत्सर्वस्य प्रसिद्धं जगति कतिपये योगिनो यद्विदन्ति ज्योतिस्तद्विप्रकारं सवितुरवतु वो बाह्यमाभ्यन्तरं च रत्नानां मण्डनाय प्रभवति नियतोद्देशलब्धावकाशं वह्नेर्दावादिदग्धुं निजजडिमतया कर्तुमानन्दमिन्दोः यच्च त्रैलोक्यभूषा विधिरघदहनं ह्लादिवृष्ट्याशु तद्वो बाहुल्योत्पाद्यकार्याधिकतरमवतादेकमेवार्कतेजः मीलचक्षुर्विजिह्मश्रुतिजडरसनं निघ्नितघ्राणवृत्तिः स्वव्यापाराक्षमत्वपरिमुषितमनः श्वासमात्रावशेषं विस्त्रस्ताङ्गं पतित्वा स्वपदपहरतादश्रियं वोर्कजन्मा कालव्यालावलीढं जगदगद इवोत्थापयन् प्राक्प्रतापः निःशेषं नैशमम्भः प्रसभमपनुदन्नश्रुलेशानुकारी स्तोकस्तोकापनीतारुण रुचिरचिरादस्तदोषानुषङ्गः दाता दृष्टिं प्रसन्नां त्रिभुवननयनस्याशु युष्मद्विरुद्धं वध्यात् ब्रध्नस्य सिद्धाञ्जनविधिरपर प्राप्तनो अर्चिः प्रचारः भूत्वा जृम्भस्य भेत्तुः ककुभि परिभवारम्भभूः शुभ्रभानोः बिभ्राणा बभ्रुभावं प्रसभमभिनवां भोजजृम्भा प्रगल्भा भूषा भूयिष्ठशोभा त्रिभुवनभवनस्यास्य वैभाकरी प्राक् विभ्रान्तिभ्राजमाना विभवतु विभवोद्भूतये सा विभावः संसक्तं सिक्तमूलादभिनवभुवनोद्यान कौतूहलिन्या यामिन्या कन्ययेवामृत करकलशावर्जितेन अमृतेन अर्कालोकः क्रियाद्वो
मुद मुदय शिरश्चक्रवालालवालात् उद्यन्बाल प्रवाल प्रतिम रुचिरः पादप प्राक् प्ररोहः भिन्नं भासारुणस्य क्वचिदभिनवया विद्रुमाणां त्विषेव त्वङ्गन्नक्षत्ररत्नद्युतिनिकरकरालान्तरालं क्वचिच्च नान्तर्निशेषकृष्णश्रियमुदधिमिव ध्वान्तराशिं पिबंस्तात् और्व पूर्वोऽप्यपूर्वोऽग्निरिव भवदघ प्लुष्टये अर्कावभासः गन्धर्वैर्गध्यपद्यव्यतिकरित्तवचो हृद्यमातोऽद्यवाद्यैः आद्यैर्यो नारदाद्यैः मुनिभिरभिनुतो वेदवेद्यैर्विभिद्य आसाध्यापध्यतेयं पुनरपि च जगद्यौवनं सद्य उद्यन् उद्योतो द्योतितद्यौर्द्यतु दिवसकृतः असौ अवध्यानिवोद्य आवानैश्चन्द्रकान्तैः चन्द्रकान्तैश्च्युततिमिरतया तानवात्तारकाणाम् एणां कालोकलोपादुपहत महसामोषधीनां लयेन आरादुप्रेक्ष्यमाणा क्षणमुदयतटान्तर्हितस्याहिमांशोः आभा प्राभातिकीवो अवतु न तु नितराम् तावदाविर्भवन्ति सा नौ सा नौदये नारुणित दळपुनर्यौवनानां वनानाम् आलीमालीढपूर्वा परिहृतकुहरो कुहरोपान्तनिम्ना तनिम्ना भावो भावोपशान्तिं दिशतु दिनपतेर्भासमाना समाना राजी राजीवरेणोः समसमयमुदे तीवयस्यावयस्य उज्जृम्भाम्भोरुहाणां प्रभवति पयसां या श्रियेणोष्णतायै पुष्णात्यालोकमात्रं न तु दिशति दृशां दृश्यमाना विघातं पूर्वाद्रेरेव पूर्वं दिवमनु च पुनः पावनी दिङ्मुखानाम् एनां स्यैनी विभासौ नुदतु नुतिपदैकास्पदं प्रोक्तनीवः वाचां वाचस्पतेरप्यचलभिदुचिताचार्यकाणां प्रपञ्चैः वैरञ्चानां तथोच्चारित चतुररुचां चाननानां चतुर्णाम् उच्येतार्चासु वाच्यच्युतिषु चिचरितं यस्य नोच्चैर्विविच्य प्राच्यं वर्चश्चकासच्चिरमुपचिनुतात्तस्य चण्डार्चिषो वः मूर्ध्न्यद्रेहे धातुरागस्तरुषु किसलयो विद्रुमौघः समुद्रे दिङ्मातङ्गोत्तमाङ्गेष्वभिनवनिहितः सान्द्रसिन्दूररेणुः सीम्निप्योम्नश्च हेम्नः सुरशिखरिभुवो जायते यः प्रकाशः शोणिं नासौ खरांशो रुषसि दिशतु वः शर्मशोभैकदेशः अस्ताद्रीशोत्तमाङ्गे श्रितशशिनि तमः कालकूटे निपीते यातिः व्यक्तिं पुरस्तादरुणकिसलये प्रत्युषः पारिजाते उद्यन्त्यारक्तपीताम्बरविशदत्तरोद्वीक्षितात् तीक्ष्णभानोः लक्ष्मीर्लक्ष्मीरिवास्तु स्फुट कमलपुटावाश्रया श्रेयसे वः नोदन्वाञ्जन्मभूमिर्न तदुदर भुवो बान्धवा कौस्तुभाद्या यस्याः पद्मं न पाणौ न च नरकरिपुरस्थली वासवेश्म तेजोरूपापरैव त्रिषु भुवनतलेष्वादधाना व्यवस्थाम् सा श्रीश्रेयांसि दिश्यादशिशिरमहसो मण्डलाग्रोद्गतावः रक्षन् त्वक्षुण्णहेमोपलपटलमलम् लाघवादुत्पतन्तः पातङ्गाः पङ्क्वज्ञाजितपवनजवा वाजिनस्ते जगन्ति येषां वीतान्यचिह्नोन्नयमपि वहतां मार्गमाख्यातिमेरौ उद्यन्नुद्धामदीप्तिः द्युमणि मणिशिलावेदिका जातवेदाः प्लुष्टाः पृष्ठेषु पातैः अतिनिकटतया दत्तदाहातिरेकैः
एकाः क्रांत कृत्स्न त्रिदिव अथ पृथु श्वास शोषा श्रमेण तीव्रोदन्यास्त्वरत्नमहित विहतये सप्तयः सप्त सप्तेः अभ्याशाकाश गंगा जल सरल गला वाग्नता ग्राननावः मत्वान्यान् पार्श्वतोष्वान् स्फटिक तटदृश दृष्ट देहा द्रवन्ति व्यस्ते हन्यस्त संध्येयमिति मृदुपदा पद्मरागोपलेषु सादृश्या दृश्यमूर्तिर्मरकतकटके क्लिष्टसूता सुमेरोः मूर्धन्या वृत्तिलब्ध ध्रुव गतिरवतु प्रध्नवाहावलिर्वह हेलालोलं वहन्ती विषधरदमनस्याग्रजेनावकृष्टा स्वर्वाहिन्या सुदूरं जनितजवजया स्यन्दनस्य स्वस्य देन निर्व्याजं तायमाने हरितिमलिनिजे स्फीतफेनाहितश्रीः अश्रेयांस्यश्वपङ्क्तिः शमयतु यमुने वापरातापनीवः मार्गोपान्ते सुमेरोर्नुवति कृतनतौ नाकधाम्नां निकाये वीक्ष्य व्रीडानतानां प्रतिकुहरमुखं किन्नरीणां मुखानि सूते सूयत्यपीषज्जडगतिवहतां कन्धरार्धैर्वलद्भिः वाहानां व्यस्यतात्वः सममसमहरेः हेषितं कल्मषाणि धुन्वन्तो नीरदालीर्निजरुचिहरिताः पार्श्वयोः पक्षतुल्याः तालुत्तानैः खलीनैः खचितमुखरुचस्त्योतता लोहितेन उड्डीयेव व्रजन्तो वियति गतिवशादर्कवाहाः क्रियासुः क्षेमं हेमाद्रिहृद्यद्रुमशिखरशिरःश्रेणिशाखाशुकावः प्रातः शैलाग्ररङ्गे रजनिजवनिकापायसंलक्ष्य लक्ष्मीः विक्षिप्या पूर्वपुष्पाञ्जलिमुडुनिकरं सूत्रधारायमाणः यामेष्वङ्गेष्विवाह्नः कृतरुचिषु चतुश्चतुष्वेव चातप्रतिष्ठाम् अव्यात्प्रस्तावयन्वो जगदटनमहानाटिकां सूर्यसूतः आक्रान्त्या वाह्यमानं पशुमिव हरिणा वाहकोग्र्यो हरिणां भ्राम्यन्तं पक्षपाता जगति समरुचि सर्वकर्मैकसाक्षी शत्रुं नेत्रश्रुतीनामवजयति वयो ज्येष्ठभावे समेऽपि स्थाम्नां धाम्नां निधिर्यः स भवदघनुदे नूतनस्तादनूरुः दत्तार्घैः दूरनम्रैः वियति विनयतो वीक्षितः सिद्धसार्थैः सानाथ्यं सारथिर्वः स दशशतरुचेः सातिरेकं करोतु आपीयः प्रातरेव प्रततहिमपयः स्यन्दिनीरिन्दुभासो यः काष्ठादीपनोऽग्रे जडित इव भृशं सेवते पृष्ठतोर्कम् मुञ्चन्रश्मीन्दिनादौ दिनगमसमये संहरंश्च स्वतन्त्रस्तोत्र प्रख्यातवीर्यो विरतहरिपदाक्रान्तिबद्धाभियोगः कालात् कालोत्कर्षाल्लघुत्वं प्रसभमधिपतौ योजयन्यो द्विजानां सेवा प्रीतेन पूष्णात्मसम इव कृतस्त्रायतां सोरुणो वः शातः श्यामालतायाः परशुरिवतमोरण्यवह्नेरिवार्चिः प्राच्येवाग्रे ग्रहीतुं ग्रहकुमुदवनं प्रागुदस्तो गृहस्थः ऐक्यं बिन्धन्ध्युभूम्योरवधिरिव विधातेव विश्वप्रबोधं वाहानां वो विनेता व्यपनयतु विपन्नामधामाधिपस्य पौरस्त्यस्तो यदर्थोः पवन इव पतत्पावकस्येव धूमो विश्वस्येवादिसर्गः प्रणव इव परं पावनो वेदराशेः सन्ध्यानृत्योत्सवेच्छोरिव मदनरिपोर्नन्दिनान्दीनिनादः
सौरस्याग्रे सुखम्भो वितरतु विनतानन्दनस्यन्दनस्य पर्याप्तं तप्तचामी करकटकतटे श्लिष्टशीते तरांशौ आसीदस्यन्दनाश्वानुकृतिमरकते पद्मरागायमाणः यः सोत्कर्षां विभूषां कुरुत इव कुलक्ष्माभृदीशस्य मेरौ एनां स्यः नाय दूरं गमयतु स गुरुः काद्रवेयद्विषो वः नीत्वाश्वान् सप्तकक्षा इव नियमवशं वेत्रकल्पप्रतोदस्तूर्णं ध्वान्तस्य राशावितरजने इवोत्सारिते दूरभाजी पूर्वं पृष्ठो रथस्य क्षितिभृदधिपतीं दर्शयन् स्त्रायतां वः त्रैलोक्यास्थानदानोऽध्यत दिवसपते प्राक् प्रतीहारपालः वज्रिञ्जातं विकासी क्षणकमलवनं भासि नाभासि वह्ने तातं नत्वाश्वपार्श्वान्नय यममहिषं राक्षसा वीक्षितास्थ सप्तीन् सिञ्चत् प्रचेतः पवन भजजवं वित्तपावेदितस्त्वं वन्दे शर्वेति जल्पन् प्रतिदिशमधिपान् पातु पूष्णो ग्रणीर्वः पाशानाशान्तपालादरुणवरुणतो मा ग्रहीः प्रग्रहार्थं कृष्णां कृष्णस्य चक्रे जहिहि नहि रथो याति मे नैकचक्रः योक्तुं युग्यं विमुच्चैः श्रवसमभिलषस्यष्टमं वृत्रशत्रोः त्यक्तान्यापेक्ष विश्वोपकृतिरिति रविः शास्तियं सोवतात्वः नो मूर्च्छाच्छिन्नवाञ्छः श्रम विवशवपुर्नैव नाप्यास्य शोषी पान्तः पथ्येतराणि क्षपयतु भवतां भास्वतोऽग्रे सरसः यः संश्रित्य त्रिलोकी मटति पटुतरैः ताप्यमानो मयूखैः आरादारामलेखामिव हरित मणिश्यामलामश्वपङ्क्तिम् सीदन्तोऽन्तर्निमज्जडक्कुरमुसलाः सैकतेनाकनद्याः स्कन्दन्तः कन्दरालीः कनक शिखरिणो मेखला सुस्खलन्तः दूरं दूर्वास्थलोत्का मरकतदृशदि स्थास्नवो यन्न याताः पूष्णोऽश्वाः पूरयंस्तैस्तदवतु जवनैहुङ्कृतेनाक्रवो वः पीनोरः प्रेरिताभ्रैः चरमखुरपुटाग्रस्थितैः प्रातरद्रौ आदीर्घाङ्गेरुदस्तो हरिभिरपगता सङ्गनिःशब्दचक्रः उत्तानानूरुमूर्धा वनति हठभवद्विप्रतीपप्रणामः प्राह्णे श्रेयो विधत्तां सवितुरवतरन् व्योमवीथीं रथो वः ध्वान्तौ गध्वं स दीक्षा विधिपटु वहता प्राक्सहस्रं कराणां हर्यम्ना योगरिम्णः पदमतुलमुपानीयताध्यासनेन सश्रान्तानां नितान्तं भरमिव मरुतामक्षमाणां विसोढुं स्कन्धात् स्कन्धं प्रजन्वो व्रजिन विजितये भास्वतः स्यन्दनोऽस्तु योक्त्रीभूतान्युगस्य ग्रसितुमिव पुरो दन्दशूकान्दधानो द्वेधा व्यस्तान्भुवाहावलि विहित बृहत्पक्षविक्षेपशोभः सावित्रः स्यन्दनोऽसौ निरतिशयरय प्रीणितानूरुरेणः क्षेपीयो वो गरुत्मानिव हरतु हरिच्छाविधेय प्रचारः एकाहेनैव दीर्घां त्रिभुवन पदवीं लङ्घयन् यो लघिष्टः पृष्ठे मेरोर्गरीयान् दलित मणिदृशद्विंशि विंशन् शिरांसि सर्वस्यैवोपरिष्ठादथ च
पुनरघस्तादिवास्ताद्रिमूर्ध्नि ब्रध्नस्याव्यात्स एवं दुरधिगम परिस्पन्दनस्यन्दनो वः धूर्ध्वस्ताग्रग्रहाणि ध्वजपटपवनान्दोलितेन्दूनि दूरम् राहौ ग्रासाभिलाषादनुसरति पुनर्दत्तचक्रव्यथानि श्रान्ताश्वश्वासहेलाद्धुत विबुधधुनी निर्झराम्भांसि भद्रम् देयासुर्वोदवीयो दिवि दिवसपते स्यन्दनः प्रस्थितानि अक्षेरक्षां निबध्य प्रतिसरवलयैः योजयन्त्यो युगाग्रम् धूस्तम्भे दग्धधूपा प्रहित सुमनसो गोचरे कुबरस्य चर्चाश्चक्रे चरन्त्यो मलयजपयसा सिद्धवध्वस्त्रिसन्ध्यम् वन्दन्तेयं द्युमार्गे स नुदतु दुरितान्यंशुमन् अंशुमत्स्यन्दनो वः उत्कीर्णस्वर्णरेणुद्रुतकुरदलिता पार्श्वयोश्वदश्वैः अश्रान्तभ्रान्तचक्रक्रम निखिलमिलन्नेमिनिम्नाभरेण मेरोर्मूर्धन्यभम्बो विघटयतु रवेरेकवीथीरथस्य स्वोष्मोदक्ताम्बुरिक्तप्रकटितपुलिनोद्धूसरास्वर्धुनीव नन्तुम् नाकालयानामनिशमन अनिशमनुयताम् पद्धतिः पङ्क्तिरेव क्षोदो नक्षत्रराशेरदयरय विलच्चक्रपिष्टस्य धूलिः हेषा ह्रादो हरिणाम् सुरशिखरिधरीः पूरयन्नेमिनादो यस्याव्यात्तीव्रभानोः स दिवि भुवि यथा व्यक्तचिह्नो रथो वः निस्पन्दानां विमानावलिवितदिवां देववृन्दारकाणां वृन्दैरानन्दसान्द्रोऽध्यममपि वहतां विन्दतां वन्दितुं नो मन्दाकिन्यावमन्दः पुलिनभृति मृदुर्मन्दरे मन्दिराभे मन्दारैर्मण्डितारं दधदरि दिनकृत्स्यन्दनस्तान्मुदेवः चक्रीचक्रारपङ्क्तिं हरिरमपि च हरीन् धूर्जटिर्धूर्ध्वजान्तान् अक्षं नक्षत्रनाथोरुणमपि वरुणः कुबराग्रं कुबेरः ब्रह्मसङ्घसुराणां जगदुपकृतये नित्ययुक्तस्य यस्य स्तौतिः प्रीतिप्रसन्नोऽन्वह महिमरुचेः सोऽवतात्स्यन्दनो वः नेत्राहीनेन मूले विहितपरिकरः सिद्धसाध्यैर्मरुद्भिः पादोपान्ते स्तुतोलम् बलिहरिरभसाकर्षणाबद्धवेगः भ्राम्यन् व्योमाम्बुराशौ अशिशिरकिरणस्यन्दनः सन्ततम्भो दिश्यालक्ष्मीमपारामत्तुलितमहिमेवापरो मन्दराद्रिः यज्यायो बीजमह्नामपहततिमिरम् चक्षुषामञ्जनम् यत् द्वारम् यन्मुक्तिभाजाम् यदखिल भुवनज्योतिषामेकमोकः यद्वृष्ट्यम्भो निधानम् धरणिरससुधापानपात्रम् महद्यद्दिश्यादीशस्य भासाम् तदविकलमलम् मङ्गलम् मण्डलम् वः वेलावर्धिष्णुसिन्धोः पय इव खमिवार्धोर्गताग्र्यग्रहेऽडु स्तोकोद्भिन्नस्वचिह्ना प्रसवमिव मधोरास्यमस्यन्मनांसि प्रातः पूष्णो शुभानि प्रशमयतु शिरःशेखरी भूतमद्रेः पौरस्त्यस्योद्गभस्तिः तिमिततमतमः खण्डनम् मण्डलम् वः प्रत्युप्तस्तप्तहेमोज्ज्वल रुचिरचलः पद्मरागेण येन ज्यायः किञ्जल्कपुञ्जो यदलिकुलशितेरम्बरेन्दीवरस्य कालव्यालस्य चिह्नम्
महिततममहो मूर्ध्नि रत्नं महद्यद्दींस्तांशो प्रातरव्यात्तदविकल जगन्मण्डनं मण्डलं वः कस्त्राता तारकाणां पतति तनुरवश्याय बिन्दुर्यथेन्दुर्विद्राणां दृक्स्मरारेरुरसि मुररिपोः कौस्तुभो नोद्गभस्तिः वह्ने सापह्नवेव द्युतिरुदयगते यत्र तन्मण्डलं वो मार्तण्डीयं पुनीता दिवि भुवि च तमांसीवमुष्णन् महांसि यत्प्राच्यां प्राक्चकास्ति प्रभवति च यतः प्राच्यसा उज्जिहानादिद्धं मध्ये यदह्नो भवति ततरुचा येन चोत्पाद्यते हः यत्पर्यायेण लोकानवति च जगतां जीवितं यच्च तद्वो विश्वानुग्राहि विश्वं सृजदपि च रवेर्मण्डलं मुक्तयेस्तु शुष्यन्त्यूढानुकाराः मकर वसतयो मारवीणां स्थलीनां येनोत्तप्ताः स्फुटन्तस्तडिति तिलतुलां यान्त्यगेन्द्रायुगान्ते तच्चण्डांशोरकाण्डत्रिभुवन दहनाशङ्कया धामकृच्छ्रात् संहृत्यालोकमात्रं प्रलघु विदधतः स्तान्मुदे मण्डलं वः उद्यद्युद्यानवाप्यां बहुलतमतमः पङ्कपूरं विदार्य प्रोद्भिन्नं पत्रपार्श्वेष्वविरलम् अरुणच्छायया विस्फुरन्त्या कल्याणानि क्रियात्वः कमलमिव महन्मण्डलं चण्डभानोः अन्वीतं तृप्तिहेतोरसकृत असकृदलिकुलाकारिणा राहुणा यत् चक्षुर्दक्षद्विषो यन्न तु दहति पुरः पूरयत्येव कामं नास्तं जुष्टं मरुद्भिः यदिह नियमिनां यानपात्रं भवाब्धौ यद्वीतश्रान्तिशश्वत् भ्रमदपि जगतां भ्रान्तिमभ्रान्तिहन्ति ब्रध्नस्याव्याद्विरुद्ध क्रियमथ च हिताधायि तन्मण्डलं वः सिद्धैः सिद्धान्तमिश्रं श्रुतविधि विबुधैश्चारणैश्चाटुगर्भं गीत्या गन्धर्वमुख्यैः मुहुरहिपतिभिः यातुधानैः यतात्मा सार्धं साध्यैर्मुनीन्द्रैः मुदित तममनो मोक्षिभिः पक्षपातात् प्रातः प्रारभ्यमाणस्तुतिरवतु रविर्विश्ववन्ध्योदयो वः भासामासन्नभावादधिकतर पटोश्चक्रवालस्य तापात् छेदादच्छिन्न गच्छत्तुरगखुरपुटन्यास निःशङ्कटङ्कैः निःसङ्गस्यन्दनाङ्गभ्रमण निकषणात् पातु वस्त्रिप्रकारं तप्तांशुस्तत्परीक्षा पर इव परितः पर्यटन् हाटकाद्रिं नो शुष्कं नाकनद्या विकसितकनकाम्भोजया भ्राजितं तु प्लुष्टा नैवोपभोग्या भवति भृशतरं नन्दनोद्यानलक्ष्मीः नो शृङ्गाणि धृतानि द्रुतममरगिरेः कालधौतानि धौतानि इद्धं धामद्युमार्गे मृदयति दयया यत्र सोऽर्कोऽवताद्वः ध्वान्तस्यैवान्तहेतुर्न भवति मलिनैकात्मनः पाप्मनोऽपि प्राक्पादोपान्तभाजां जनयति न परं पङ्कजानां प्रबोधम् कर्तानि श्रेयसानामपि न तु खलु यः केवलं वासराणां सोऽव्यादेकोऽध्यमेच्छा विहित बहुबृहद्विश्वकार्योर्यमावह लोटल्लोष्टा विचेष्टः श्रितशयनतलो निःसही भूतदेहः सन्देहि प्राणितव्ये सपदि दश दिश प्रेक्षमाणोऽन्धकाराः निःश्वासायासनिष्ठः परमपरवशो जायते जीवलोकः शोकेनेवान्यलोकानुदयकृतिगते यत्र सोऽर्कोऽवतात्वः क्रामल्लोलोऽपि लोकास्तदुपकृतिकृतावाश्रितः स्थैर्यकोटिं
नृणां दृष्टिं विजिह्मां विदधदपि करोत्यन्तरत्यन्त भद्रां यस्तापस्यापि हेतुर्भवति नियमिनामेक निर्वाणदायी भूयात्स प्रागवस्थाधिकतर परिणामोदयोऽर्कश्रियेवः व्यापन्नर्तुर्न कालो व्यभिचरति फलं नोषधीर्वृष्टिरिष्टा नेष्टैस्तृप्यन्ति देवा न हि वहति मरुन्निर्मला भानि भानि आशा शान्ता न बिन्दत्यवधिमुदधयो बिभ्रति क्ष्माभृतक्ष्मां यस्मिंस्त्रैलोक्यमेव न चलति तपतिस्तात्स सूर्यश्रियेवः कैलासे कृत्तिवासा विहरति विरहत्रास देवोढकान्तः श्रान्तः शेते महाहावधि जलधि विना छद्मना पद्मनाभः योगोद्योगैकतानो गमयति सकलं वासरं स्वं स्वयं भूः भूरित्रैलोक्यचिन्ताभृति भुवनभि विभौ यत्र भास्वान् सवो व्यात् एतद्यन्मण्डलं खे तपति दिनकृतस्ता रुचोर्चींषियानि द्योतन्ते तानि सामान्ययमपि पुरुषो मण्डलेणुर्यजुंषि एवं यं वेदवेदत्रितयमयमयं वेदवेदी समग्रो वर्गः स्वर्गापवर्गः प्रकृतिरविकृतिः सोऽस्तु सूर्यश्रियेवः नाकौकः प्रत्यनीकक्षतिपटुमहसां वासवाग्रेसराणां सर्वेषां साधुपातां जगदिदमदितेरात्मजत्वे समेऽपि येनादित्याभिधानं निरतिशयगुणैरात्मनि न्यस्तमस्तु स्तुत्यस्त्रैलोक्यवन्द्यैः त्रिदश मुनिगणैः सोऽंशुमान् श्रेयसे वः भूमिं धाम्नोऽभिवृष्ट्या जगति जलमयीं पावनीं संस्मृतावप्याग्नेयीं दाहशक्त्या मुहुरपि यजमानां यथा प्रार्थितार्थैः लीनामाकाश एवामृतकरघटितां ध्वान्तपक्षस्य पर्वण्येवं सूर्योष्टभेदां भव इव भवतः पातु बिभ्रत्स्वमूर्तिं प्राकाल्योनिद्र पद्माकरपरिमलनाविर्भवत्पादशोभः भक्त्या त्यक्तोरुखेदोद्गति दिवि विनतासूनुना नीयमानः सप्ताश्वाप्तापरान्तान्यधिकमधरयन्यो जगन्ति स्तुतोलम् देवैर्देवः सपायादपर इव मुरारातिरह्नां पतिर्वः यस्त्रष्टापां पुरस्तादचल वरसमभ्युन्नहिते हेतुरेको लोकानां यस्त्रयाणां स्थित उपरि परं दुर्विलङ्घेन धाम्ना सद्यः सिद्ध्यै प्रसन्नद्युति शुभ द्युतिशुभचतुराशामुखस्ताद्विभक्तो द्वेधा वेधा इवाविष्कृतकमलरुचि सोऽर्चिषामाकरो वः साद्रिद्युर्वीनदीशा दिशति दश दिशा दर्शयन् प्राग्दृशायः सादृश्यं दृश्यते नो सदश शतदृशि त्रैदशे यस्य देशे दीप्तांशुर्वः स दिश्यादशिव युगदशादर्शितद्वादशात्मा शंशास्त्यश्वांश्च यस्याशय विदत्तिशयादन्तशूकाशनाद्यः तीर्थानि व्यर्थकानि ह्रदनद सरसीनिर्झरां भोजिनैन भोजिनीनां नोदन्वन्तो नुदन्ती प्रतिभयमशुभश्वभ्रपातानुबन्धी आपो नाकापगाया अपि कलुषमुषो मज्जतां नैव यत्र त्रातुं यातेऽन्यलोकान् स दिशतु दिवसस्यैकहेतुर्हितं वः एतत्पातालपङ्कप्लुतमिव तमसैवैकमुद्गाढमासीदप्रज्ञाता प्रतर्क्यम्
निरवगति तथा लक्षणं सुप्तमन्तः यादृक्सृष्टे पुरस्तान्निशिनिशि सकलं जायते तादृगेव त्रैलोक्यं यद्वियोगादवतु रविरसौ सर्गतुल्योदयो वः द्वीपेयोस्ताचलोऽस्मिन् भवति खलु स एवापरत्रोदयाद्रीः यायामिन्युज्ज्वलेन्दुर्द्युतिरिह दिवसोऽन्यत्र तीव्रातपः सः यद्वश्यौ देशकालाविति नियमयतो नो तु यं देशकालौ कालौ अव्यात्सः स्वप्रभुत्वाहितभुवनहितो हेतुरह्नामिनो वः व्यग्रैरग्रग्रहेन्दुग्रसन गुरुभरैः नो समग्रैरुदग्रैः प्रत्यग्रैरीषदुग्रैः उदयगिरिगतो गोगणैर्गोरयन्गाम् उद्गाढार्चिर्विलीनामर नगर नगग्राव गर्भामिवाह्नाम् अग्रे श्रेयो विधत्ते ग्लपयतु गहनं स ग्रहग्रामणीर्वः योनिसाम्नां विधाता मधुरिपुरजितो धूर्जटिः शङ्करोऽसौ मृत्युः कालोलकायाः पतिरपि धनदः पावको जातवेदाः इत्थं संज्ञाडवित्तादिवत मृतभुजां याह्यदृच्छापवृत्ताः तासामेकोऽभिधेयस्तदनुगुणगुणैः यः स सूर्योऽवताद्वः देवः किं बान्धवः स्यात् प्रियसुहृदथवाचार्य आहोस्विदर्यो रक्षा चक्षुर्नुदीपो गुरुरुतजनको जीवितं बीजमोजः एवं निर्णीयते यः क इव न जगतां सर्वथा सर्वदासौ सर्वाकारोपकारी दिशतु दशशताभीषुरभ्यर्थितं वः श्लोकालोकस्य भूत्यै शतमिति रचिताः श्रीमयूरेण भक्त्या युक्तश्चैतान् पठेद्यः सकृदपि पुरुषः सर्वपापैर्विमुक्तः आरोग्यं सत्कवित्वं मतिमतुलबलं कान्तिमायुः प्रकर्षम् विद्यामैश्वर्यमर्थं सुतमपि लभते सूत्रसूर्यप्रसादात् आरोग्यं सत्कवित्वं मतिमतुलबलं कान्तिमायुः प्रकर्षं विद्यामैश्वर्यमर्थं सुतमपि लभते सूत्रसूर्यप्रसादात् ॐ श्री सूर्यनारायणाय नमः।